सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। काशीराज्ये कस्मिंश्चित् ग्रामे आसीत् सुमतिः नाम कश्चन निर्धनः दैवभक्तः परोपकारनिरतः च सः भिक्षान्नेन जीवनं निर्वहति स्म। कदाचित् तस्य मनसि जिज्ञासा उत्पन्ना, जीवने परमसुखी कः इति ज्ञातव्यम् इति। कदाचित् अमूल्यवस्त्राभरणभूषितः कश्चन धनिकः देवालयम् आगतवान्। सुमतिः तत्समीपं गत्वा अपृच्छत्, भवतः जीवनं सुखमयं स्यात् ननु इति। तदा सः धनिकः अवदत्, मम प्रभूतम् ऐश्वर्यं तु अस्ति, किन्तु सन्तानभाग्यमेव नास्ति। समीपस्थे ग्रामे धनपालः नाम कश्चन अस्ति, सः सुखी स्यात् इति। सुमतिः धनपालसमीपम् अगच्छत्। धनपालः अवदत्, मम जीवने अपि सुखं नास्ति। मम 4 पुत्राः सन्ति, प्रभूतम् ऐश्वर्यमपि अस्ति, किन्तु ते पुत्राः न सद्गुणसम्पन्नाः विद्यावन्तः च, तस्मात् मम जीवनं दुःखमयं जातम् अस्ति। समीपस्थे ग्रामे विद्वान् कश्चन अस्ति, सः एव मत्तः अपि सुखी स्यात् इति। सुमतिः विदुषः समीपं गत्वा पृच्छत्, किं भवतः जीवनं सुखमयमस्ति इति। तदा विद्वान् अवदत्, वेदशास्त्रादिषु मम विशेषगतिः अस्ति, किन्तु राजसम्मानादिकं कदापि न प्राप्तं मया। सम्पत्तिसुखमपि नास्ति मम जीवने। एतस्य ग्रामस्य प्रमुखः सुखी स्यात्, यतः सम्मानः, धनम्, अधिकारः च अस्ति तस्य। अतः सः मत्तः अपि सुखी इति। सुमतिः ग्रामप्रमुखं दृष्ट्वा अपि अपृच्छत्, किं भवान् परमसुखी इति। तदा ग्रामप्रमुखः अवदत्, मम सम्मानधनाधिकारादिकं स्यात्, किन्तु पत्नीपुत्रादयः अधीनाः अधिकारिणः च न मम विधेयाः, तस्मात् सन्तृप्तिः नास्ति मम जीवने। समीपस्थे ग्रामे सुमतिः नाम कश्चन अस्ति, स तु अविवाहितः, परोपकारी, भिक्षान्नजीवी च, अतः सः एव सुखी स्यात् इति। अन्यस्य मुखात् स्वस्य प्रशंसां श्रुत्वा सुमतिः सन्तृप्तिं प्राप्य ततः निर्गतवान्।